परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच, किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमा अधिभूतं च किं प्रोक्तं अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेस्मिन् मधुसूदना प्रयाणे काले च कथं जीयोऽसि नित्यथां पिहि। श्रीभगवानुवाच, अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्रा देहे देह वृताम्बरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यत्र याति समद्भावम् याति नास्ति तत्र संशयः अन्यं वापि स्मरभावं तजन्त्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर् मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयान् कविं पुराणम् अनुशासितारम् अनोरणीयं समनुस्मरेद्या सर्वस्य दातारमचिन्त्यरूपम् आदित्यवर्णं तमस परस् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव ब्रुवोर्मध्ये प्रणाम अवेश्य सम्यक् सतं परं पुरुषम् उपैति दिव्यम् अक्षरं वेदविदो वदन्ति विशन्ति यज्जतयो वीतरागः परिच्यन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षये सर्वद्वाराणि संयाम्य मनोरथि निरुद्ध्य च मूर्ध्यनाध्यात्मनः प्राणम् आस्तितो योगधारणम् ॐ इत्येकाक्षरं ब्रह्म व्याहरन् मम अनुस्मरन् या प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततम् यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुप्येत पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आ ब्रह्म भुवनालोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय
पुनर्जन्म न विद्यते। सहस्रयुग प्रायाणन्तम् अहर्याद् ब्रह्मणो विदुः रात्रिं युग सहस्रनाथम् तीहो रात्र विधो जनाः। अव्यक्ताव्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंख्यके। भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्रयागमे वशः पार्थ प्रभवत्यहरागमे। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। अव्यक्तोऽक्षर इत्युक्तास्तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम। पुरुषस्य परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततं। यत्र काले तनावृत्यम् आवृत्यं चैव योगिनः प्रयाता यान्ति तं कालम् वक्षामि भरत शब। अग्ने ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म धूम्रो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते। शुक्ल की स्नेह गति है ते जगत शाश्वत मते एक यम यात्य नावते अन्यया वत ते पुनः तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।